இன்று கிருத்திகை விரத நன்னாள். இந்த வருடத்தினுடைய கடைசி தினம். வருகின்ற புத்தாண்டு அனைவரது விருப்பங்கள் அனைத்தும் நிறைவேற, இதுவரை இருந்த கஷ்டங்கள், ஆயிரம் ஆயிரம் பிரச்சனைகள் அனைத்தும் நீங்க முருகப்பெருமானை மனதார தியானித்து கொண்டு ஒரு முறை கேளுங்கள். கட்டாயம் முருகப்பெருமான் நமக்கு அருள் செய்வான். மேலும் ஆயிரம் ஆயிரம் மந்திரங்களை கொண்டு முருகப்பெருமானை ஸ்தோத்திரம் செய்தால் என்ன பலன் கிடைக்குமோ அந்த பலனை தரவல்ல முருகப்பெருமானுடைய 1000 திருநாமங்கள் அடங்கிய ஸ்தோத்திரத்தை தான் இப்போ நம்ம பாராயமானது செய்ய போகிறோம். ஸ்ரீ சுப்பிரமணிய சஹஸ்ரநாம ஸ்தோத்திரம். ऋषय ऊचुः सर्वशास्त्रार्थ तत्त्वज्ञ सर्वलोकोपकारक वयं चातितयः प्राप्ता आतिथेयोऽसि सुव्रत ज्ञानदानेन संसार सागरात्तारयस्वनः कलौ कलुषचित्ताये नरा पापरताः सदा केन स्तोत्रेण मुच्यन्ते सर्वपातकबन्धनात् इष्टसिद्धिकरं पुण्यं दुःखदारिद्र्यनाशनं सर्वरोगहरं स्तोत्रं सूतनो वक्तुमर्हसि. श्रीसूत उवाच शृणुध्वं ऋषयः सर्वे नैमिषारण्यवासिनः तत्त्वज्ञानतपोनिष्ठाः सर्वशास्त्रविशारदाः स्वयंभुवा पुरा प्रोक्तं नारदाय महात्मने तदहं सम्प्रवक्ष्यामि श्रोतुं कौतूहलं यदि. ऋषय ऊचुः किमाग भगवान् ब्रह्मा नारदाय महात्मने सूतपुत्र महाभाग वक्तुमर्हसि साम्प्रतं. श्रीसूत उवाच दिव्यसिंहासनासीनं सर्वदेवैरभिष्टुतं साष्टाङ्गं प्रणिपत्यैनं ब्रह्माणं भुवनेश्वरं नारदः परिपप्रच्छ कृताञ्जलिरुपस्थितः. नारद उवाच लोकनाथसुरश्रेष्ठ सर्वज्ञकरुणाकर षण्मुखस्य परं स्तोत्रं पावनं पापनाशनं हे धातः पुत्रवात्सल्या तद्वदः प्रणताय मे उपदिश्यतु मामेवं रक्ष रक्ष कृपानिधे. ब्रह्मोवाच शृणु वक्ष्यामि देवर्षे स्तवराजमिदं परं मातृकामालिकायुक्तं ज्ञानमोक्षसुखप्रदं सहस्राणि च नामानि षण्मुखस्य महात्मनः यानि नामानि दिव्यानि दुःखरोगहराणि च तानि नामानि वक्ष्यामि कृपया त्वयि नारद. जपमात्रेण सिद्ध्यन्ति मनसा चिन्तितान्यपि इहामुत्र परं भोगं लभते नात्र संशयः. इदं स्तोत्रं परं पुण्यं कोटियज्ञफलप्रदं सन्देहो नात्र कर्तव्यः शृणु मे निश्चितं वचः. ॐ अस्य श्री सुब्रह्मण्य सहस्रनाम स्तोत्र महामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः सुब्रह्मण्यो देवता शरजन्माक्षय इति बीजं शक्तिधरोक्षय कार्तिकेय इति शक्तिः क्रौञ्चधर इति कीलकं शिखिवागण इति कवचं षण्मुखाय इति ध्यानं श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः. ओं शं ओंकारस्वरूपाय ओजोदराय ओजस्विने सुहृदाय हृष्टचित्तात्मने भास्वररूपाय अंगुष्ठाभ्यां नमः. ओं रं षट्कोणमध्यनिलयाय षट्किरीटधराय श्रीमते षडाधाराय तर्जनीभ्यां नमः. ओं वं षण्मुखाय सरजन्मने शुभलक्षणाय शिखिवागणाय मध्यमाभ्यां नमः. ओं नं कृशाणुसम्भवाय कवचिने कुक्कुटध्वजाय अनामिकाभ्यां नमः. ओं भं कन्दर्पकोटिदीप्यमानाय द्विषट्भागवे द्वादशाक्षाय कनिष्ठिकाभ्यां नमः. ओं वं खेटधराय खड्गिने शक्ति अस्ताय करदलकरपृष्ठाभ्यां नमः. ओं शं ओंकारस्वरूपाय ओजोदराय ओजस्विने सुहृदाय कृष्टचित्तात्मने भास्वररूपाय हृदयाय नमः. ओं रं षट्कोणमध्यनिलयाय षट्किरीटधराय श्रीमते षडाधाराय शिरसे स्वाहा.
ॐ वं षण्मुखाय सरजन्मने शुभलक्षणाय शिखिवागणाय शिखायै वसटे ॐ नं कृशाणुसम्भवाय कवचिने कुक्कुटध्वजाय कवचाय हुम् ॐ भं कन्दर्पकोटिदीप्यमानाय द्विषड्भागवे द्वादशाक्षाय नेत्रत्रयाय वौषटे ॐ वं खेटधराय खड्गिने शक्ति अस्ताय अस्त्राय फट् भूर्भुवस्सुवरोमिति दिग्बन्धः ध्यानं ध्यायेत् षण्मुखमिन्दुकोटिसदृशं रत्नप्रभाशोभितं भालार्कद्युतिषट्किरीटविलसत्केयूरहारान्वितं कर्णालम्बितकुण्डलप्रविलसद्घण्टस्थलाशोभितं काञ्चीकङ्कणकिङ्किरीरवयुतं शृङ्गारसारोदयं ध्यायेदीप्सितसिद्धितं शिवसुतं श्रीद्वादशाक्षं गुहं केटं कुक्कुटमङ्कुशं च वरदं पाशं धनुश्चक्रकं वज्रं शक्तिमसिं च शूलमभयं दोर्भिर्धृतं षण्मुखं देवं चित्रमयूरवागणगतं चित्राम्बरालङ्कृतम् अचिन्त्यशक्तिरणगस्त्वक्षोभ्यस्तत्पराजितः अनाथवत्सलो मोघस्त्वच्छोकोऽप्यजरो भयः अत्युधारो ह्यगहरस्त्वदग्रण्यो द्विजासुतः अनन्तमहिमापारोऽनन्तसौख्यप्रदो व्ययः अनन्तमोक्षधोनादिः अप्रमेयोऽक्षरोच्युतः अकल्मषोऽभिरामोऽग्रधुर्यश्चामितविक्रमः अनाथनाथो ह्यमलो ह्यप्रमत्तोऽमरप्रभुः अरिन्दमोऽखिलाधारस्त्वणिमादिगुणोऽग्रणीः अचञ्चलोऽमरस्तुत्यो ह्यकलङ्गोऽमितासनः अग्निभूरणवद्याङ्गो ह्यद्भुतोऽभीष्टदायकः अतीन्द्रियो प्रमेयात्मा ह्यदृश्यो व्यक्तलक्षणः आपद्विनाशकस्त्वार्य आड्य आगमसंस्तुतः आर्तसंरक्षणस्त्वाद्य आनन्दस्त्वार्यसेवितः आश्रितेष्टार्थवरद आनन्द्यार्थफलप्रदः आश्चर्यरूप आनन्द आपन्नार्तिविनाशनः इभवक्त्राणुजस्तुष्ट इभासुरहरात्मजः इतिहासश्रुतिस्तुत्य इन्द्रभोगफलप्रदः इष्टापूर्तफलप्राप्तिः इष्टेष्टवरदायकः इहामुत्रेष्टफलद इष्टदस्तीन्द्रवन्दितः ईडनीयस्त्वशीपुत्र ईप्सितार्थप्रदायकः इति भीतिहरश्चेड्य ईशणात्रयवर्जितः उदारकीर्तिरुद्योगी चोत्कृष्टोरुपराक्रमः उत्कृष्टशक्तिरुत्साह उदारश्चोत्सवप्रियः उज्जृम्भ उद्भवश्चोग्र उदग्रश्चोग्रलोचनः उन्मत्त उग्रशमन उद्वेगनोग्नरेश्वरः गुरुप्रभावचोदीर्ण उमापुत्र उदारदीः ऊर्ध्वरेतस्तुतस्तूर्ध्व गदिदस्तूर्ध्वपालकः ऊर्जितस्तूर्ध्वगस्तूर्ध्व ऊर्ध्वलोकैकनायकः ऊर्जावानूर्जितोद्धार ऊर्जितोर्जितसाधनः ऊर्जितोर्जितशासनः ऋषिदेवगणस्तुत्य ऋणत्रयविमोचनः ऋजुरूपोह्यजुगर ऋजुर्मार्गप्रदर्शनः ऋतम्भरोह्यजृप्रीत ऋषभस्त्वद्धितस्तुतः रुलितोद्धारकोलूत भवपाशप्रभञ्जनः येणाङ्गदरसत्पुत्र एकयेनो विनाशनः ऐश्वर्यदश्चैन्द्रभोगी चैदिहश्चैन्द्रवन्दितः ओजस्वीचौषधिस्थान ओजोदश्चौदनप्रदः औदार्यशील औमेय औग्र औन्नत्तदायकः औदार्य औषधकर औषधं चौषधाकरः अंशुमानंशुमालीड्य अम्बिकातनयोन्नतः अन्धकारिसुतोन्धत्व आरिचाम्बुजलोचनः अस्तमायोमराधीशो ह्यस्पष्टो तोकपुण्यतः अस्तामित्रोस्तरूपश्चात् कलत्सुगदिदायकः कार्तिकेयः कामरूपः कुमारः क्रौञ्चधारणः कामदः कारणं काम्यः कमनीयः कृपाकरः काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः कीर्तिकृत्कुक्कुटधरः कूटस्थः कुवलेक्षणः कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः कुशाणुसम्भवः क्रूरः क्रूरघ्नः
कलितापकृत् कामरूपः कल्पतरुः कान्तः कामितदायकः कल्याणकृत्क्लेशनाशः कृपालु करुणाकरः खलु शक्नक्रियाशक्तिः कठोरः कवचीकृति कोमलाङ्गः कुशप्रीतः कुत्सितघ्नः कलाधरः ख्यातः केटधरः खड्गी कट्वाङ्गी कलनिग्रहः ख्यातिप्रदः केचरचः केचरेशः ख्यातेः केचरस्तुतः खरतापकरस्वस्थः केचरः केचराश्रयः खण्डेन्दुमौलितनयः केलः केचरपालकः कस्तलः खण्डितार्कश्च केचरी जनपूजितः गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः कोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः कतिप्रदो गुणनिधिः गम्भीरो गिरिजात्मजः गूढरूपो गदगरो गुणाधीशो गुणाग्रणीये गोधरो गगनो गुप्तो गर्वग्नो गुणवर्धनः गुह्यो गुणज्ञो गीतिज्ञो गतादङ्गो गुणाश्रयः गद्यपद्यप्रियो गुण्यो गोस्तुतो गगणीचरः गगणीयचरित्रश्च गतक्लेशो गुणार्णवः घूर्णिताक्षो गृणिनिधिः घनगम्भीरघोषणः घण्टानादप्रियो घोषो घोराघौगविनाशनः गणानन्दो घर्महन्ता गृणावान् घृट्टिपादकः गृणी गृणाकरो घोरो घोरदैत्यप्रहारकः घटितैश्वर्यसन्दोगो गणार्तो गणसङ्क्रमः चित्रकृच्चित्रवर्णश्च चञ्चलश्चपलद्युतिः चिन्मयश्चित्स्वरूपश्च चिरानन्दश्चिरन्तकः चित्रकेलिश्चित्रतरः चिन्तनीयश्च मत्कृतिः चोरग्नचतुरश्चारुचामीकरविभूषणः चन्द्रार्ककोटिसदृश चन्द्रमौलितनूभवः चादिताङ्गश्चत्महन्ता चेदिताखिलपातकः छेदीकृततमक्लेश छत्रीकृतमगायशाग छादिताशेषसन्ताप चुरितामृतसागरः छन्नत्रैगुण्यरूपश्च छाते अच्छिन्नसंशयः छन्दोमयश्चन्दगामी छिन्नपाशश्च शिच्छदः जगद्भिदो जगत्पूज्यो जगज्येष्ठो जगन्मयः जनको जाह्नवी सूनुगोधितामित्रो जगद्गुरुः जयी जितेन्द्रियो जैत्रो जरामरणवर्जितः ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः जम्बारिवन्द्यो जयदो जगज्जनमनो अरः जगदानन्दजनको जनजाड्यापहारकः जपाकुसुमसङ्काशो जनलोचनशोभनः जनीश्वरोजितक्रोधो जनजन्मनिपर्हणः जयदो जन्तुतापग्नो जितदैत्यमगाव्रजः जितमायो जितक्रोधो जितसङ्गो जनप्रियः चञ्चानिलमगावेगो जरिताशेषपातकः जर्जरीकृतदैत्यौगो जल्लीरीवाद्यसम्प्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमगानिधिः टङ्कारनृत्तविभवः टङ्कवज्रध्वजाङ्कितः टङ्किताखिललोकश्च टङ्कितैनस्तमो रविः डम्बरप्रभवो डम्बो डम्बो डमरुकप्रियः डमरोत्कटसन्नादो डिम्बरूपस्वरूपकः डक्कानादप्रीतिकरो ढालितासुरसङ्कुलः डौकितामरसन्दोगो ढुण्डिविघ्नेश्वरानुजः
तत्त्वज्ञस्तत्त्वगस्तीव्रः तपोरूपस्तपोमयः त्रयीमयस्त्रिकालज्ञः त्रिमूर्तिस्त्रिगुणात्मकः त्रिशेषस्तारकारिगी तापज्ञस्तापसप्रियः तुष्टिदस्तुष्टिकृत्तीक्ष्ण तपोरूपस्त्रिकालवित् स्तोतास्तव्यस्तव प्रीतः स्तुतिस्तोत्रं स्तुतिप्रियः स्थितस्थायी स्थापकश्च स्थूलसूक्ष्मप्रदर्शकः स्थविष्टस्थविरस्थूलकः स्थानदस्थैर्यतस्थिरः तान्तोदयापरो दाता दुरितघ्नो दुरासदः दर्शनीयोदयासारो देवदेवोदयानिधिः दुरादर्शो दुर्विगाख्यो दक्षो दर्पणशोभितः दुर्धरो दानशीलश्च द्वादशाक्षो द्विषड्भुजः द्विषट्कर्णो द्विषड्बाहुगो दीनसन्तापनाशनः दन्तुशूकेश्वरो देवो दिव्यो दिव्याकृतिर्दमः दीर्घवृत्तो दीर्घबाहुगो दीर्घदृष्टिर्दिवस्पतिः दण्डो दमयिता दर्पो देवसिंहो दृढौ व्रतः दुर्लभो दुर्गमो दीप्तो दुःप्रेक्ष्यो दिव्यमण्डनः दुरोदरग्नो दुःखग्नो दुरारिग्नो दिशाम्पतिः दुर्जयो देवसेनेशो दुर्ज्ञेयो दुरतिक्रमः दम्भो दृप्तश्च देवर्षिः दैवज्ञो दैवचिन्तकः दुरन्धरो धर्मपरो धनदो धृतिवर्धनः धर्मेशो धर्मशास्त्रज्ञो धन्वी धर्मपरायणः धनाध्यक्षो धनपतिः धृतिमान् धूतकिल्बिषः धर्मगेतुर्धर्मशूरो धर्मकृद्धर्मविद्ध्रुवः दादाधीमान् धर्मचारी धन्यो धुर्यो धृतौ व्रतः नित्योत्सवो नृत्यतृप्तो निर्लेपो निश्चलात्मकः निरवध्यो निराधारो निष्कलङ्को निरञ्जनः निर्ममो निरहङ्कारो निर्मोगो निरुपद्रवः नित्यानन्दो निरातङ्गो निष्प्रपञ्चो निरामयः निरवध्यो निरीहश्च निर्धर्षो निर्मलात्मकः नित्यानन्दो निर्जरेशो निस्सङ्गो निगमस्तुतः निष्कण्टको निरालम्बो निष्प्रत्योगो निरुद्भवः नित्यो नियतकल्याणो निर्विकल्पो निराश्रयः नेता निधर्नैकरूपो निराकारो नदीसुतः पुलिन्दकन्यारमणः पुरुजित्परमप्रियः प्रत्यक्षमूर्तिप्रत्यक्षकः परेशः पूर्णपुण्यदः पुण्याकरः पुण्यरूपः पुण्यपुण्यपरायणः पुण्योदः परमं ज्योतिः पुण्यकृत् पुण्यवर्धनः परानन्दः परतरः पुण्यकीर्तिः पुरातनः प्रसन्नरूपः प्राणेशः पन्नगः पापनाशनः प्रणतार्ति अरपूर्णः पार्वतीनन्दनप्रभुः पूतात्मा पुरुषप्राणः प्रभवः पुरुषोत्तमः प्रसन्नपरमस्पष्टः परौ परिवृटः परः परमात्मा परब्रह्म परार्थप्रियदर्शनः पवित्रपुष्टिदः पूर्तिः पिङ्गलपुष्टिवर्धनः पापहारी पाशधरः प्रमत्तासुरशिक्षकः पावनः पावकः पूज्यः पूर्णानन्दपरात्परः पुष्कलप्रवरः पूर्वः पितृभक्तपुरोगमः प्राणदः प्राणिजनकः प्रतिष्ठः पावकोद्भवः परब्रह्मस्वरूपश्च परमैश्वर्यकारणो परिर्धितः पुष्टिकरः प्रकाशात्मा प्रतापवान्
प्रज्ञापरप्रकृष्टार्थः पृथुपराक्रमः फणीश्वरः फणिवरः फणामणिविभूषणः फलदफल हस्तश्च पुल्लाम्बुजविलोचनः पडुचाडितपापौगः फणिलोकविभूषणः बाहुलेयो बृहद्रूपो बलिष्ठो बलवान् बली ब्रह्मेश विष्णुरूपश्च बुद्धो बुद्धिमताम्बरः बालरूपो ब्रह्मगर्भो ब्रह्मचारी बुधप्रियः बहुश्रुतो बहुमतो ब्रह्मण्यो ब्राह्मणप्रियः बलप्रमतनो ब्रह्मा बहुरूपो बहुप्रदः बृहद्भानुतनुद्भूतो बृहत्सेनो बिलेशयः बहुबाहुर्बलश्रीमान् बहुदैत्यविनाशकः बिलद्वारान्तराळस्थो बृहत्शक्तिर्धनुर्धरः बालार्कद्युतिमान् बालो बृहद्वक्षा बृहद्धनुः भव्यो भोगीश्वरो भाव्यो भवनाशो भवप्रियः भक्तिगम्यो भयकरो भावज्ञो भक्तसुप्रियः भुक्तिमुक्तिप्रदो भोगी भगवान् भाग्यवर्धनः भ्राजुष्णुर्भावनो भर्ता भीमो भीमपराक्रमः भूदितो भूतिकृद्भोक्ता भूतात्मा भुवनेश्वरः भावको भीकरो भीष्मो भावकेष्टो भवोद्भवः भवतापप्रशमनो भोगवान् भूतपावनः भोज्यप्रदो भ्रान्तिनाशो भानुमान् भुवनाश्रयः भूरिभोगप्रदो भद्रो भजनीयो विषक्वरः मगासेनो मगोदारो मगाशक्तिर्मगाद्युतिः मगाबुद्धिर्मगावीर्यो मगोत्साहो मगाबलः मगाभोगी मगामायी मेधावी मेकली मगान् मुनिस्तुतो मगामान्यो मगानन्दो मगायशाग मगोर्जितो माननिधिः मनोरथफलप्रदः मगोदयो मगापुण्यो मगाबलपराक्रमः मानदो मदितो माली मुक्तामालविभूषणः मनोहरो मगामुख्यो मगर्धिर्मूर्तिमान् मुनिः मगोत्तमो मगोपायो मोक्षदो मङ्गलप्रदः मुदाकरो मुक्तिदाता महाभोगो मगोरगः यशस्करो योगयोनिर्योगिष्ठो यमिनाम्बरः यशस्वी योगपुरुषो योग्यो योगनिधिर्यमी यतिसेव्यो योगयुक्तो योगविद्योगसिद्धितः यन्त्रो यन्त्री च यन्त्रज्ञो यन्त्रवान् यन्त्रवाहकः यातनारहितो योगी योगीशो योगिनाम्बरः रमणीयो रम्यरूपो रसज्ञो रसभावनः रञ्जनो रञ्जितो रागी रुचिरो रुद्रसम्भवः रणप्रियो रणोदारो रागद्वेषविनाशनः रत्नार्ची रुचिरो रम्यो रूपलावण्यविग्रहः रत्नाङ्गदधरो रत्नभूषणो रमणीयकः रुचिकृत् रोचमानश्च रञ्जितो रोगनाशनः राजीवाक्षो राजराजो रक्तमाल्यानुलेपनः राजद्वेदागमस्तुत्यो रजसत्त्वगुणान्वितः रजनीशकलारम्यो रत्नकुण्डलमण्डितः रत्नसन्मौलिशोभाढ्यो रणन्मञ्जीरभूषणः लोकैकनाथो लोकेशो ललितो लोकनायकः लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः लोकबन्धुर्लोकधाता लोकत्रयमगायितः इति स्कन्दपुराणे ईश्वरप्रोक्ते ब्रह्मनारदसंवादे श्री सुब्रह्मण्यसहस्रनामस्तोत्रं सम्पूर्णम्।